त्वं साक्षादात्मासि नित्यं व्रतं वच्मि सत्यं वच्मि अपत्वं माम् अपवक्तारम् अपश्रोतारम् अपदातारम् अपधातारम् अवानोचानमवशिष्यम् अपपश्चात्ताद् अपपुरस्ताद् अवोत्तरात्ताद् अपदक्षिणात्ताद् अपचोर्ध्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्ताद् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयिलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्य नमो राकपतये नमो पद्मपतये नमो विघ्नपतये नमस्ते अस्तु लंबोदराय कीटदन्ताय विघ्नविनाशने वरदमूर्तये शिवपुत्राय नमो नमः। ओम श्री महागणपतये नमः। इदं शर्करेण ओम श्री महाशर्करेण ब्रह्मणस्पतिः बोधाभ्रातः ओम श्री महागणपतये नमः। इदं पंचामृतस्थानं प्रयामि ओम श्री महागणपतये नमः। ओम तच्छं जोरारुणीमहे घातुं यज्ञाय घातुं यज्ञपतये दैवीर्ति स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगादिवेशजं शम्य अश्वपतेहिं चतुष्पदें ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रवान् स भूतुं विस्ततो रुद्वाहम् अर्चरिष्टशाम्बुरं पुरुषमेदं सर्वं यद्भूतं यच्चपव्यम् उतामदत्तशेषार्हं यदन्नेनादिरभूति एतावानस्य महिमाम् अदोऽध्यायाञ्च पुरुषः पादोऽस्य विश्वभूतानि कृपादाश्यमतं द्वीं कृपादूतवायितपुरुषः पादो